हरिः ओम्, नमस्सर्वेभ्यः। अद्य 19-2000-तमवर्षस्य फेब्रवरी मासस्य 15 दिनाङ्के गीतासोपानद्वितीयभागस्य 22वीं कक्षार्थं सर्वेभ्यः स्वागतम्। अस्तु, बहुकालानन्तरं वयं मिलन्तः स्मः। वयमेकवारं गतकक्षायाः पुनरावर्तनं दृष्ट्वा वयमग्रे चराम। अत्र गतकक्षायां द्वादशे पाठे कश्चित् यतति सिद्धये इत्यस्मिन् पाठे चिच्छन इत्यनयोः प्रत्यययोः वयम् अध्ययनं वयं कृतवन्तः। तत्र चिच्छन इमौ प्रत्ययौ सर्वदा प्रश्नपदैः एव भवतः इत्यपि वयं ज्ञातवन्तः। अत्र चिच्छन पुनः इमौ प्रत्ययौ यत्र अनिश्चितार्थक अर्थः भवति अथवा यत्र स्पष्टता न भवति अथवा यत्र दृढता न भवति विषये तेषु स्थलेषु अनयोः प्रत्यययोः प्रयोगः भवति इति वयं ज्ञातवन्तः। अत्र चिच्छन यदि वयं पूर्वमेव जानीमः अत्र प्रश्नपदैः एव भवतः इति। अत्र प्रश्नपदैः इत्युक्ते पुनः किम् इति प्रश्नपदं तस्य प्रश्नपदस्य अथवा तस्य प्रातिपदिकस्य पुनः त्रिषु लिङ्गेषु रूपाणि एवं भवन्ति कः का किम् इति। पुनः एतेषां कः का किम् इत्येतेषाम् अपि पुनः वचनविभक्तिभेदेन प्रत्येकं शब्दस्य अथवा प्रत्येकं लिङ्गस्यापि पुनः एकविंशतिविभक्तिरूपाणि भवन्ति इति वयं ज्ञातवन्तः। अत्र यथा कः कौ के कं कौ कां कान् केन काभ्यां केचित् इत्येवं कैः इत्येवं यदि पश्यामः तत्र एकविंशतिरूपाणि भवन्ति। इत्येतैः रूपैः सह पुनः चिच्छन प्रत्ययो भवतः। अत्र कश्चित् कौचित् केचित् कञ्चित् कौचित् कांश्चित् इत्येवं रूपाणि भवन्ति इति वयं ज्ञातवन्तः। तथैव तत्र पुनः पुंलिङ्गे नपुंसकलिङ्गे स्त्रीलिङ्गे अपि भवन्ति। अत्र प्रश्नपदैः इत्युक्ते केवलम् एते एव नास्ति, पुनः अत्र प्रश्नपदानि पुनः अन्यानि पदानि अपि सन्ति यथा कथं कदा कुत्र इत्येवं यत्र अन्यप्रश्नपदानि भवन्ति तेषाम् अपि पुनः चिच्छन प्रत्ययः भवन्ति इति वयं ज्ञातवन्तः। अत्र पुनः विशेषणविशेष्यभावः अपि भवति। उदाहरणार्थं कश्चित् बालकः, काचित् महिला, किञ्चित् पुस्तकम् इत्येवं तत्र पुनः विभक्तिवचन लिङ्गभेदाः भवन्ति। इत्येवं रीत्या वयं गतपाठे वयम् अधीतवन्तः। तत्र पुनः अन्ये केपि ये केपि प्रश्नाः सन्ति चेत् प्रष्टुं शक्नुवन्ति। अस्तु, वयम् अग्रे गच्छामः। अत्र पुनः द्वादशे पाठे एव कश्चित् यतति सिद्धये इत्यस्मिन् पाठे पुनः कानिचन सुभाषितानि त्रीणि दत्तानि सन्ति, वयमेकवारं पठित्वा वयम् अवगच्छामः। अत्र प्रथमं सुभाषितमस्ति, पर्यन्तो लभ्यते भूमेः समुद्रस्य गिरेरपि न कथञ्चिन् महीपस्य चित्तान्तः केनचित् क्वचित्। अत्र पर्यन्तः नाम सीमा, द बार्डर्। अत्र भूमेः अथवा पृथ्व्याः सीमा भवति, तथैव समुद्रस्यापि सीमा भवति, गिरेः नाम पर्वतस्य पर्वतस्यापि सीमा भवति, परन्तु महीपस्य नाम नृपस्य अथवा राज्ञः मनसि यः चित्तान्तः अस्ति अथवा यः यत् चिन्तनम् अस्ति तस्य तु सीमा न भवति इति अस्य सुभाषितस्य अर्थः भवति। अत्र पुनः केनचित् बै एनिवन् आर् बै सम्वन्, क्वचित् इत्युक्ते कुत्रचित् इति अर्थः, समवेर्, कथञ्चित् सम्मौ। सो नोबडी केन् नो द नो वाट् ईस् देयर् इन् द मैण्ड् आफ् राजा।
तथा अर्थः भवति. तथैव द्वितीयं सुभाषितमस्ति, मिथ्यारूपं न सन्दर्श्यं केनचित् कर्हिचित् क्वचित्, यथार्थे अवगते सद्यो दुर्गतिस्तस्य जायते. अत्र पुनः केनचित् कर्हिचित् क्वचित् इति त्रीणि पदानि चिदन्तानि सन्ति. अत्र केनचित् बै एनिवन् आर् बै सम्वन्, कर्हिचित् इत्युक्ते कदाचित् इति अर्थः, क्वचित् इत्युक्ते कुत्रचित्, कदाचित् कुत्रचित् केनचित् मिथ्यारूपम् असत्यं रूपं न दर्शनीयं, यदि तथा भवति तर्हि यदि तादृश असत्यरूपम् अस्माभिः दर्श्यते तदानीं यदि असत्यरूपम् अन्यैः ज्ञायते अथवा अवगम्यते तर्हि दुर्गतिः एव भवति इति अर्थः भवति. तथैव तृतीयं सुभाषितं, न कश्चिदपि जानाति किं कस्य श्वो भविष्यति, अतः श्वः करणीयानि कुर्यात् अद्यैव बुद्धिमान्. अत्र कोऽपि न जानाति कस्य किं भवति श्वः, अग्रे किं भवति इति केनापि न ज्ञायते, अतः श्वः यानि कार्याणि करणीयानि सन्ति तानि अद्यैव कुर्मः, यथा तादृशं यः करोति सः बुद्धिमान् इति अस्य सुभाषितस्य अर्थः भवति. अत्र पुनः कश्चित् इति चिदन्तप्रयोगः दृश्यते. इत्येवं रीत्या त्रीणि सुभाषितानि सन्ति. अत्र एतेषु सुभाषितेषु चित्सन प्रयोगौ भवतः. अनन्तरम् अग्रे गीतायाः द्वौ श्लोकौ दत्तौ स्तः. अत्र न जायते म्रियते वा कदाचित्, नायं भूत्वा भविता वा न भूयः, अजो नित्यः शाश्वतोऽयं पुराणः, न हन्यते हन्यमाने शरीरे. अत्र श्रीभगवान् कृष्णः आत्मनः विषये वदति, न जायते म्रियते वा, आत्मा इति कदाचित् आत्मा जननं न प्राप्नोति, मरणमपि न प्राप्नोति कदाचित् सम् ओवर् सम् एनी टैम्. तथैव अयमात्वा आत्मा कदापि न आसीत्, कदापि न भविष्यति, इत्युक्ते तस्य एवम् आसीत् एवं भविष्यति इत्येवं वक्तुं न शक्नुमः. किमर्थम् इत्युक्ते अयमात्मा अजः, तस्य जननं नास्ति, अयमात्मा नित्यः शाश्वतः तथैव पुराणः अपि अस्ति इति, अतः सः आत्मा न हन्यते, सः तस्य आत्मनः हननं न भवति, यद्यपि शरीरस्य हननं अथवा नाशः भवति इति अस्य श्लोकस्य अर्थः भवति. अत्र पुनः कदाचित् इति चित् प्रयोगः भवति. अनन्तरम् अग्रिमश्लोकः, नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः, अज्ञानेनावृतं ज्ञानं तेन मोह्यन्ति जन्तवः. अत्र पुनः कस्यचित् सम्बडीस् कस्यचित् पापं कदापि विभुः नाम देवः कदापि न स्वीकरोति, न आदत्ते इति अर्थः. तथैव न चैव सुकृतं, तथैव सुकार्यं यत् भवति तदपि प्रभुः न स्वीकरोति इति अर्थः भवति. पुनः जन्तवः ये सन्ति तेषां ज्ञानं सर्वदा अज्ञानम् इति आच्छादनेन आवृतं भवति. यदि आच्छादनस्य अपसारणं कृत्वा तस्य ज्ञानस्य अवगमनं जन्तोः भवति, तदानीं तेन ज्ञानेन जन्तूनां मोक्षः भवति इति अस्य श्लोकस्य अर्थः भवति. अत्र पुनः कस्यचित् इति चित् प्रत्ययप्रयोगः अस्ति. तथैव अन्ते काचित् सूक्तिरपि वर्तते अस्य पाठस्य अन्ते, असतां सङ्गदोषेण साधवो यान्ति विक्रियाम् इति. अत्र असतां नाम दुर्जनाः अथवा दुर्जनानाम् इति अर्थः. असत् सत् इति सुजनः, असत् इति दुर्जनः. अत्र असत् शब्दस्य तकारन्तशब्दस्य बहु षष्टिबहुवचनरूपम् असताम् इत्युक्ते
दुर्जनानाम् इति अर्थः. यद्यपि दुर्जनानां सम्बन्धः भवति साधूनाम् अथवा सुजनानाम् अथवा सज्जनानां, तर्हि तादृशसज्जनाः अपि विक्रियां कुर्वन्ति. विक्रियां नाम यत् कार्यं यथा करणीयं तथा न कुर्वन्ति इति अर्थः भवति. तथैव यदि असतां सङ्गदो साधवाः अपि विक्रियां कुर्वन्ति यदि तेषां सम्पर्कः असतां कृते भवति चेत्. अत्र किमर्थम् अत्र उदाहरणमस्ति, दुर्योधनप्रसङ्गेन भीष्मः गोहरणे गतः. यद्यपि भीष्मः सुजनः आसीत् तथापि भीष्मस्य सम्बन्धः दुर्योधनेन यदा भवति तदानीं भीष्मः अपि गोहरणं कृतवान् इति उदाहरणं दत्तमस्ति. अस्तु, अग्रे किञ्चित् चाटुश्लोकमपि दृष्ट्वा गच्छामः. अत्र चाटुश्लोकः इति कश्चन श्लोकः अस्ति. पुनः अत्र अद्याष्टमी इति नवमी इति चतुर्दशी इति ज्योतिष्यवचोपवसन्ति भक्त्या अहो श्रुतेस्तत्त्वमसि इति वाक्यं न विश्वसन्ति इति अद्भुतम् एतदेव इति. अत्र सरलसंस्कृतेन अर्थः दत्तः अस्ति. अद्य अष्टमी, अतः भोजनं न क्रियते. अद्य नवमी, अतः उपवासः आचार्यते. अद्य चतुर्दशी, कारणतः उपवासः क्रियते मया. इत्येवम् इत्यादीनि वचनानि बहुधा श्रूयन्ते लोके. एवं वयं बहुवारं शृणुमः. तादृशेषु दिनेषु उपवासस्य आचरणात् पुण्यम् इति ज्योतिषकैः यदुक्तं तत्र विश्वसन्तः जनाः एवं व्यवहरन्ति. सो ये जनाः ज्योतिषकैः उक्तेषु वाक्येषु तेषां श्रद्धा भवति ते जनाः एवं वदन्ति, अद्य अष्टमी अतः भोजनं न खादामि, अद्य नवमी अतः उपवासं करोमि इत्येवं वदन्ति. किन्तु तत्त्वमसि इति श्रुतेः वाक्यं यदस्ति अथवा प्रभृतिषु वाक्येषु तत्त्वमसि इत्येतानि वाक्यानि सन्ति, तेषु प्रभृतेषु वाक्येषु जनाः विश्वासं न कुर्वन्ति. अत्र केवलं बाह्याचरणे अधिकश्रद्धा, तत्त्वे अश्रद्धा च लोकस्य स्वभावः भवति प्रायः. अत्र बाह्याचरणं यद्भवति, खादनं धरणम् इत्येवं, तत्रैव अधिकश्रद्धा भवति जनानां. परन्तु स्वतत्त्वे तेषां श्रद्धा न भवति इति अस्य श्लोकस्य अर्थः भवति. अस्तु, अग्रे गच्छामः. अत्र अग्रिमपाठः एतावत्पर्यन्तं यान् विषयान् वयं दृष्टवन्तः ते विषयाः सर्वे अपि सामान्यविभक्तिविषयाः अथवा चिच्छनप्रत्ययाः अथवा सङ्ख्याविषयान् वयं दृष्टवन्तः एतावत्पर्यन्तं गीतासोपनद्वितीयभागे. परन्तु इतः परं त्रयोदशपाठः आरभ्य अत्र पुनः नूतनः विषयः भवति. तत्र पुनः प्रथमः विषयः अस्ति लकारः इति. अत्र त्रयोदशे पाठे लृट् लकारस्य विवरणम् अस्ति. तत्पूर्वम् एकवारं वयं लकारः इत्युक्ते कः इति वयं जानीमः. अत्र पूर्वस्मिन्नेव सोपाने वयं ज्ञातवन्तः लकारः इत्युक्ते सामान्यतया आङ्ग्लभाषया टेन्स् अण्ड् मूड्स् इति वक्तुं शक्यते. अत्र पुनः लकाराः इत्युक्ते टेन्स् इत्युक्ते पुनः वर्तमानकालः, भविष्यत्कालः, भूतकालः इत्येवं विभिन्नकालाः, पुनः एवं विभिन्नकालाः भवन्ति. अत्र पुनः संस्कृतभाषायां दशलकाराः सन्ति इत्यपि वयं ज्ञातवन्तः. एकवारं तस्य पुनस्मरणं कुर्मः. एते एव ते दशलकाराः. अत्र लट् आरभ्य लृङ् पर्यन्तं दशलकाराः भवन्ति. सो क्रमः एवं भवति, लट् लकारः, लिट् लकारः, लुट् लकारः, लृट् लकारः, लेट् लकारः, लोट् लकारः, तथैव लङ् लकारः, लिङ् लकारः, लुङ् लकारः, लृङ् लकारः. अत्र पुनः लट् लकारः सर्वदा वर्तमानकाले भवति. उदाहरणं भवति, गच्छति,
पठति इत्येवं भवति. अनन्तरं लिट् लकारः सर्वदा भूतकाले एव भवति. उदाहरणं बभूव, उवाच, चोरयामास इत्येवम् उदाहरणानि भवन्ति. अनन्तरं लुट् लकारः इति वदामश्चेत् तत्र पुनः भविष्यत्काले लुट् लकारस्य प्रयोगः भवति. उदाहरणं भविता, कर्ता इत्येवं भवन्ति. अनन्तरं लिट् लकारस्य प्रयोगः भविष्यत्काले भविष्यति, गमिष्यति इत्येवं रूपाणि. अनन्तरं लेट् लकारः केवलं वेदे एव दृश्यते, अत्र वेदलकारः इत्यपि उच्यते. अनन्तरं लोट् लकारः यत्र आज्ञा प्रार्थना भवति तत्र लोट् लकारस्य प्रयोगः भवतु, गच्छतु, आगच्छतु इत्येवम्. अनन्तरं लङ् लकारः पुनः भूतकाले लङ् लकारप्रयोगः, उदाहरणम् अभवत्, अगच्छत् इत्येवम्. अनन्तरं लिङ् लकारः अत्र पुनः लिङ् लकारे भेदद्वयमस्ति, अत्र विधिलिङ् लकारः आशीर्लिङ् लकारः इति. पुनः विधिलिङ् लकारस्य उदाहरणं भवेत्, आशीर्लिङ् लकारस्य उदाहरणं भूयात्. अनन्तरं लुङ् लकारः सर्वदा भूतकाले एव भवति, उदाहरणम् अभूत्. अत्र पुनः ऋङ् लकारः यत्र हेतुहेतुमद् भावादिलिङ्गनिमित्तं भवति तत्र ऋङ् लकारः भवति, अत्र उदाहरणम् अभविष्यत्. अत्र पुनः पश्यामश्चेत् वर्तमानकाले एकः एव लकारः अस्ति, पुनः भूतकाले त्रयः लकाराः सन्ति, लिट् लङ् लुङ् इति. अत्र पुनः तत्र लकारभेदः अस्ति इदानीं वयं न पश्यामः, अस्माकं पाठ्यक्रमे केवलं लङ् लकारः एव भवति भूतकालस्य निमित्तं. पुनः भविष्यत्काले लकारद्वयं भवति, लुट् लकारः, लृट् लकारः इति. अत्र पुनः अस्माकं पाठ्यक्रमे केवलं लृट् लकारः एव अस्ति. अनन्तरं इत्येवं वयं जानीमः. अनन्तरम् अत्र गीतासोपनप्रथमभागे वयं लट् लकारः, लट् लकारं, लृट् लकारं, लोट् लकारं, लङ् लकारं वयम् अधीतवन्तः. सो वि हाव् कम्प्लीटेड् दीस् फोर्. सो इदानीम् अस्मिन् गीतासोपनद्वितीयभागे वयम् इतोपि त्रीन् लकारान् वयं पठामः. अत्र लिङ् लकारः, लृङ् लकारः, पुनः लृट् लकारः. अत्र लृट् लकारः गतसोपाने अपि आसीत्, परन्तु गतसोपाने केवलं परस्मैपदीनां रूपाणि एव दत्तानि सन्ति. इदानीम् अस्मिन् गीतासोपनद्वितीयभागे लृट् लकारे आत्मनेपदीनामपि रूपाणि वयं पश्यामः. अत्र त्रयः लकाराः नूतनाः भवन्ति अस्मिन् स्तरे. पुनः यदि लकारः इति भवति तत्र पुरुषभेदः भवति, तथैव वचनभेदः अपि भवति. पुरुषः प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः इत्येवं त्रयः पुरुषाः, एकवचनं, द्विवचनं, बहुवचनम् इत्येवं त्रीणि वचनानि अपि भवन्ति. अत्र लट् लकारं स्वीकुर्मश्चेत् तत्र पुनः गच्छति, गच्छतः, गच्छन्ति इत्येवं नवरूपाणि पुरुषवचनभेदानुसारं भवति. इत्येवं प्रत्येकं लकारस्यापि नवरूपाणि भवन्ति एकस्य धातोः. यदि एक धातुं स्वीकुर्मश्चेत् तदा गं वा भू वा इत्येवम् एकं धातुं स्वीकुर्मश्चेत् तस्य धातोः दशसु लकारेषु नवनवरूपाणि भवन्ति. सो इति वयं ज्ञातवन्तः. सो एतावत्पर्यन्तं ये केपि प्रश्नाः सन्ति चेत् प्रष्टुं शक्नुवन्ति. अत्र लृट् लकारः इति त्रयोदशपाठे अस्ति. अत्र लृट् लकारः भविष्यत्काले लृट् लकारः भवति. यथा वयं गीतासोपानप्रथमभागे अधीतवन्तः, गमिष्यति, पठिष्यति इत्येवं रूपाणि यानि भवन्ति तानि एव लृट् लकाररूपाणि इति उच्यते. अस्मिन् पाठे आत्मनेपदीनां रूपाणि वयं पश्यामः. अत्र यथा वयं पूर्वमेव उक्तं वचनपुरुषानुसारं नवरूपाणि. अत्र पुनः लट् लकार आत्मनेपदरूपाणि वयं जानीमः. अत्र वर्धते इति स्वीकुर्मः चेत् वर्धते, वर्धेते, वर्धन्ते, वर्धसे, वर्धेते, वर्धध्वे, वर्धे, वर्धावहे, वर्धामहे इत्येवं लट् लकारे नवरूपाणि. अत्र पुनः लृट् लकारे वर्धिष्यते, वर्धिष्येते, वर्धिष्यन्ते, वर्धिष्यसे, वर्धिष्येथे, वर्धिष्यथे, क्षम्यतां, वर्धिष्येथे, वर्धिष्यध्वे, वर्धिष्ये, वर्धिष्यावहे, वर्धिष्यामहे इत्येवं रूपाणि. अत्र वर्धिष्येथे इति भवति, अत्र दोषः अस्ति, क्षम्यताम्. अत्र यथा लट्लकार अन्तिमरूपाणि, अन्तिम उच्चारणं यथा भवति, यत् ते, एते, अन्ते, यसे, एथे, द्वे, ये इत्येवं यद् उच्चारणम् अन्ते भवति तदेव उच्चारणम् अत्र पुनः लृट् लकारस्य अपि भवति.
अत्र पुनः अन्य अस्य अर्थः तु समानः भवति, यथा भविष्यत्कालस्य अर्थः भवति तथैव सहायवर्थः अत्र पुनः आत्मेपदीरूपाणामपि भवति। अस्तु, एकं कुर्मः, अस्माकम् अभ्यासार्थम् अत्र अधः कानिचन रूपाणि, लट्लकाररूपाणि दत्तानि सन्ति, तेषां नवरूपाणि वयं वदामः। अत्र द्वयं स्वीकृत्य, अत्र धातुद्वयं स्वीकृत्य तयोः धातोः पुनः नवनवरूपाणि वयं वदामः। वन्दिष्यते, वन्दिष्येते, वन्दिष्यन्ते, वन्दिष्यसे, वन्दिष्येथे, वन्दिष्यद्वे, वन्दिष्ये, वन्दिष्यावहे, वन्दिष्यामहे, वर्तते, वर्तिष्यते, वर्तिष्येते, वर्तिष्यन्ते, वर्तिष्यसे, वर्तिष्येथे, वर्तिष्यद्वे, वर्तिष्ये, वर्तिष्यावहे, वर्तिष्यामहे, शोभते, शोभिष्यते, शोभिष्येते, शोभिष्यन्ते, शोभिष्यसे, शोभिष्येते, शोभिष्यद्वे, शोभिष्ये, शोभिष्यावहे, शोभिष्यामहे, लोकते, लोकिष्यते, लोकिष्येते, लोकिष्यन्ते, लोकिष्यसे, लोकिष्येथे, लोकिष्यद्वे, लोकिष्ये, लोकिष्यावहे, लोकिष्यामहे, मोदते, मोदिष्यते, मोदिष्येते, मोदिष्यन्ते, मोदिष्यसे, मोदिष्यते, मोदिष्यद्वे, मोदिष्ये, मोदिष्यावहे, मोदिष्यामहे, द्योतिष्यते, द्योतिष्येते, द्योतिष्यन्ते, द्योतिष्यसे, द्योतिष्येते, द्योतिष्यद्वे, द्योतिष्ये, द्योतिष्यावहे, द्योतिष्यामहे, भासते, भासिष्यते, भासिष्येते, भासिष्यन्ते, भासिष्यन्ते, भासिष्यसे, भासिष्यसे, भासिष्येते, भासिष्यद्वे, भासिष्ये, भासिष्यावहे, भासिष्यामहे, ईक्षते, ईक्षिष्यते, सम्यक्, ईक्षिष्येते, ईक्षिष्यन्ते, ईक्षिष्यते, ईक्षिष्येते, ईक्षिष्यद्वे, ईक्षिष्ये, ईक्षिष्यावहे, ईक्षिष्यामहे, स्वदते, स्वदिष्यते, स्वदिष्येते, स्वदिष्यन्ते, स्वदिष्यसे, स्वदिष्येते, स्वदिष्यद्वे, स्वदिष्ये, स्वदिष्यावहे, स्वदिष्यामहे, अण्ड् कम्पते, कम्पिष्यते, कम्पिष्येते, कम्पिष्यन्ते, कम्पिष्यसे, कम्पिष्येते, कम्पिष्यद्वे, कम्पिष्ये, कम्पिष्यावहे, कम्पिष्यामहे, मन्यते, मन्स्यते, मन्स्येते, मन्स्यन्ते, मन्स्यसे, मन्स्येते, मन्स्यद्वे, मन्स्ये, मन्स्यावहे, मन्स्यामहे, श्येते, शयिष्यते, शयिष्येते, शयिष्यन्ते, शयिष्यसे, शयिष्येते, शयिष्यद्वे, शयिष्ये, शयिष्यावहे, शयिष्यामहे, क्रीणीते, क्रेष्यते, क्रेष्येते, क्रेष्यन्ते, क्रेष्यसे, क्रेष्येते, क्रेष्यद्वे, क्रेष्ये, क्रेष्यावहे, क्रेष्यामहे, कुरुते, करिष्यते, करिष्येते, करिष्यन्ते, करिष्यसे, करिष्येते, करिष्यद्वे, करिष्ये, करिष्यावहे, करिष्यामहे,
अन्तिमं भुङ्क्ते भुङ्क्ते भोक्ष्यते भोक्ष्यते भोक्ष्यन्ते भोक्ष्यसे भोक्ष्येते भोक्ष्यद्वे भोक्ष्ये भोक्ष्यावहे भोक्ष्यामहे। अस्तु, अद्यतनकक्षायाः संक्षेपः। अत्र कश्चित् यतति सिद्धये इत्यस्मिन् द्वादशे पाठे सुभाषितानि अनन्तरं श्लोकान् वयम् अधीतवन्तः, तथैव सूक्तिं चातुश्लोकमपि वयम् अधीतवन्तः, तथैव अद्यतनपाठे लकारः इति कश्चन अंशः अस्माकं गीतासोपानद्वितीयभागे अस्ति। तत्र पुनः गतसोपानस्य लकारपरिचयं पुनस्मरणं कृतवन्तः। तत्र पुनः त्रयोदशे पाठे सागरतीरविहारः इत्यस्मिन् पाठे लृट् लकारस्य प्रयोगं वयम् आत्मनेपदिनः प्रयोगं वयं ज्ञातवन्तः। सो दट्स् आल् फार् टुडेस् सेशन्। थेङ्क्स् फार् वाचिङ्ग् दिस् वीडियो आन्लैन्। प्लीस् सब्स्क्रैब् टु दिस् चेनल् संस्कृत डाट् टुडे टु वाच् मोर् वीडियोस् लैक् दिस् अण्ड् शेर् दिस् वीडियो वित् युर् फ्रेण्ड्स् एण्ड् इण्ट्रेस्टेड् पीपल् आर् ग्रूप् अण्ड् मेक् यूस् आफ़् द कमेण्ट् सेक्षन् टु पोस्ट् आन्सर्स् टु द अभ्यासस् आर् एनी फीड्बेक् आर् सजेशन्स् अबौट् दिस् सेशन् आर् सीरीस्। यु केन् पोस्ट् इन् द कमेण्ट् सेक्षन् and click on the like button below the video if you like this video. Thank you. Thanks for watching this video online. Let us meet in the next session. Dhanyavadaha.